श्रीगुरुभ्यो नमः। एकैश्वर्ये स्थितोऽपि प्रणतवसुतले यस्वयं कृत्तिवासः कान्तासंमिश्रदेहोऽप्यविषयमनसा यः पुरस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपितनभिर्विस्मृतो नापिमानः सन्मार्गालोकनाय व्यपनेतु समस्तामसीं मृत्युवीशः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म श्री श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। यत्तु वदन्ति इत्यारभ्य पठनीयमस्ति। यत्तु वदन्ति समासग्रहणं न नियमाः किन्तु विध्यर्थमेव। अस्माभिः चिन्तितम् अत्र सिद्धान्ती नियमवादी पूर्वपक्षी विध्यर्थवादी। नियमवादिनः पूर्वपक्षी नाम विध्यर्थवादी एव स्यात् इति। अतः समासग्रहणं न नियमार्थम्। इतः प्रभृति कश्चन नैयायिकानां पक्षः, नैयायिकानाम् अयमेव सिद्धान्तः पक्षः, तं पक्षम् अनूद्य खण्डनं करोति। समासग्रहणं न नियमार्थम्। कुतः? नैयायिकस्य मते वाक्यस्य समासस्य च भेदः, वाक्यस्य समासस्य कोऽपि भेदो नास्ति। पदं नाम किं? नैयायिकमते शक्तं पदं। वाक्यं नाम तादृशपदसमूहः, तादृशपदसमूहः वाक्यं। पदसमूहः यथा वाक्ये वर्तते तथा समासेऽपि वर्तते इति कृत्वा वाक्यलक्षणम् उभयत्रापि समानम् इति कृत्वा उभयत्रापि व्यपेक्षारूपसामर्थ्यमेव। वाक्यञ्च सामान्यतः रामो गच्छति इति वाक्यं वा भवतु, राजपुरुषः इति वाक्यं वा भवतु, उभयत्रापि वाक्ये शक्तिर्नास्ति एव। वाक्यम् इत्यत्र केवलं पदे एव शक्तिर्भवति। पदस्य पदार्थे एव शक्तिः, पदमेव शक्तं भवति। कदापि वाक्यं शक्तं न भवति इति तस्य पक्षः। नाम पदैः पदार्थाः, पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः इति नियमानुसारेण पदमेव शक्तं भवति, वाक्यं कदापि शक्तं न भवति। पदानामेव शक्तिः, पदैः पदार्थाः उपस्थाप्यन्ते, उपस्थापितानां पदार्थानां परस्परं सम्बन्धः यः उच्यते तत् संसर्गमर्यादया भासते। तत्र शब्दानां किमपि कार्यं नास्ति। सः संसर्गमर्यादा इत्युच्यते। संसर्गमर्यादा आकाङ्क्षा योग्यता सन्निधि इत्यादिकं वदन्ति खलु। तत्र विषयतात्रयं सर्वेषां परिचितमिति मन्ये। प्रकारताख्यविषयता, विशेष्यताख्यविषयता, सांसर्गिताख्यविषयता इति विषयतात्रयं तर्कसङ्ग्रहादिषु पाठयन्ति। नाम विशेषणं विशेष्यं उभयोस्सम्बन्धः। साहित्यपरिभाषया अस्माभिः इदमेव वक्तव्यं चेत् विशेषणं विशेष्यम् अनयोर्विद्यमानः सम्बन्धः इदमेव खलु। तद् वाक्येन यदा उच्यते वाक्यस्य किमपि दायित्वं नास्ति। वाक्ये सति किं भवति इत्युक्तौ संसर्गमर्यादा इति या मर्यादा वर्तते सा मर्यादा कार्यं करोति। तत्र विशेषणविशेष्यभावः ज्ञायते। तदपि आकाङ्क्षादिवशादेव, वाक्यस्य कार्यं न इति। वैयाकरणाः कुत्रचित् स्थले मीमांसकाश्च एते अनेन अंशेन विरोधं कुर्वन्ति। वैयाकरणास्तु अस्माकं वाक्यमन्यत् समासः अन्यः इति तु प्रथमं। नाम वाक्याद् यादृशः बोधो भवति। राज्ञः पुरुषः इति वाक्यम् इति स्वीकुर्वन्तु। रामो गच्छति इति वाक्यं मास्तु। अस्माकं सौकर्यार्थं राज्ञः पुरुषः इति वाक्यं, राजपुरुषः इति समासः। अनयोः मध्ये कः भेदः? एकत्र व्यपेक्षारूपसामर्थ्यं, वाक्ये व्यपेक्षारूपसामर्थ्यं, अपरत्र एकार्थीभावरूपसामर्थ्यं। बोधेपि वैलक्षण्यमस्ति। राज्ञः पुरुषः इति षष्ठीस्थले राजसम्बन्धवान् पुरुषः इति सामान्यतः, समासात् तु राजसम्बन्ध्यभिन्नः पुरुषः इति अभेदांशः, वैशिष्ट्यांशः यः अस्ति। नाम पिण्डी सौकर्यार्थं वक्तव्यं चेत् पिण्डीभूतः इत्यर्थः। अनयोर्भेदो न ज्ञायते। अभिन्नः इति कथनेन अयं न राजा नापि पुरुषः, अयं राजपुरुषः। राजपुरुषः इत्युच्यते। तत्र राजत्वं भायात् मा वा भायात्, सा अन्या कथा। कुतः एवं कथं स्वीकुर्वन्ति इत्युक्तौ अस्माकं सर्वेषां केवलं समासस्थले एव न, अस्माकं वर्णव्यवस्थैव एवं। वयं तु स्फोटवादिनः। स्फोटे वर्णाः न सन्ति, परन्तु इदानीं राम इति शब्दः उच्चार्यते चेत् अक्षराणि न भान्ति वा?
वर्णाः न भान्ति वा? भान्ति एव। तर्हि वर्णस्फोटे वर्णो नास्ति इत्यस्य को अर्थः? यद् अस्माकं प्रतिभायां नागच्छति तत् तादृशमस्ति इति कथनेपि प्रयोजनं नास्ति चेत् तत्र कीदृशीं व्यवस्थां कल्पयन्ति? सत्यं स्फोटेः वर्णाः न सन्ति चेदपि ध्वनिषु विद्यमानाः वर्णाः एव तत्र आरोप्यन्ते, अतः स्फोटोऽपि वर्णवद् भाति। वस्तुतः सः वर्णवान् नास्ति, स्फोटे वस्तुतः वर्णाः न सन्ति, परन्तु ध्वनिषु विद्यमानाः वर्णाः तत्र आरोप्यन्ते इति कृत्वा भ्रमभ्रान्तिवशात् तथा भान्ति इति कृत्वा स्फोटेऽपि वर्णभारमस्ति, परन्तु तत् किम्? आरोपितमिति विशेषः। अतः आरोपरहितं स्थलं नास्ति अस्माकम् इति कृत्वा राजपुरुषः इति सामासिकस्थलेऽपि इतरपदार्थ किं तद् लौकिके विग्रहवाक्ये यः अर्थः भाति तत्र आरोपे अस्माकं कापि क्षतिर्नास्ति। किम् अत्र इदं किमर्थं वक्तव्यं? यदा ह्यः अपि मया किञ्चित् उक्तं, यदा येन सह वादः क्रियते, यः पूर्वपक्षी तद्बुद्धिः तस्य सिद्धान्तः कः, तस्य बुद्धिः का इति तद्रीत्या आलोचनीयं। सः यादृशान् आक्षेपान् करोति तन्मतरीत्यैव समाधानं वक्तव्यम् इति। इदानीं सः एतादृशान् अस्मान् प्रति आपत्तिं कर्तुमेव न शक्नोति, कुतः मम सर्वत्रैव तथैव व्यवस्था। यथा अद्वैतवेदान्तशास्त्रमस्ति, किञ्चित् उदाहरणार्थं वदामि। तेषां मते सर्वं मिथ्या इति। तन्मते यः सर्वं मिथ्या इति वदति, तन्मते इदं सत्यं स्यात् इति एकं स्थलं प्रदर्श्यते चेत् कोऽपि दोषः, तदपि इदमपि दुष्टं स्यात् इदमपि दुष्टं स्यात् इति आपादयितुमेव न शक्यते। कुतः? तस्य सर्वं मते तस्मिन् मते सर्वं मिथ्यैव। यः सर्वं मिथ्या इति वदति, अत्र दोषः भवति अत्र दोषः भवति इति कथनेन कोऽपि उपयोगो नास्ति, इष्टं सिद्ध्यत्येव खलु। खण्डनयुक्तिः इत्युच्यते। सिद्धान्तेऽप्यध्वनियोजयध्वं, यां युक्तिम् अहं प्रदर्शयामि तामेव युक्तिं भवानपि स्वीकृत्य मां खण्डयतु, मम इष्टापत्तिः। खलु वा? इदं शास्त्रस्य सामर्थ्यं, यया युक्त्या अहं पूर्वपक्षिणं खण्डयामि तामेव युक्तिं स्वीकृत्य युक्तिदार्ढ्यात् सिद्धान्तिनं खण्डयितुं भवतां सामर्थ्यमस्ति, इष्टापत्तिः। कुतः? तत्र कस्याश्चित् व्यक्तेः वाक्यं निर्भरं नास्ति, युक्तेः भारः अस्ति। युक्तिः चेत् सिद्धान्तयुक्तिमपि खण्डयति, इष्टापत्तिः। युक्तिः पूर्वपक्षिखण्डमतं खण्डयति, इष्टापत्तिः इति। तद्वदत्रापि नैयायिकस्य तु प्रथमं किमस्ति? वाक्ये शक्तिरेव नास्ति। अतएव ते किं वदन्ति? चित्रगुः इति समासे पूर्वपदेन उत्तरपदार्थप्रधानम् पूर्वपदार्थप्रधानम् इति अस्माकं व्यवहारः अस्ति खलु। ते तं व्यवहारमेव आधारीकृत्य यत्र उत्तरपदार्थप्राधान्यं तत्र उत्तरपदे लक्षणा क्रियते, कदाचित् पूर्वपदे लक्षणा क्रियते। पूर्वपदे उत्तरपदं किमर्थं? केवलं तात्पर्यग्राहकं। कुतः? तेषामपि वाक्ये शक्तिर्नास्ति इति वदन्ति खलु। वाक्ये शक्तिर्नास्ति चेत् मुक्तावल्यादिषु इदं प्रतिपादितं। वाक्ये शक्तिर्नास्ति चेत् चित्रगुः इति पदद्वयमिति तेनापि अङ्गीकर्तव्यं। पदद्वयं चेत् अवश्यं तन्मते वाक्यमेव। तर्हि चित्रगुः इत्यत्र चित्रगुसम्बन्धी स्वामी इत्यर्थः समुदायात् प्रतीयते चेत् वाक्ये शक्तिरागतैव इति कृत्वा वाक्यशक्तिर्नास्ति इति सः कथं ब्रूयात्? अवश्यं तेन। अतः तादृशस्थले ते कीदृशीं व्यवस्थां कुर्वन्ति? चित्रगु इत्यत्र चित्रशब्दस्यैव अयमर्थः इति वदन्ति। गोशब्दः तात्पर्यग्राहकः। चित्रशब्दस्य कः अर्थः? चित्रगुस्वामी इत्यर्थः। गोशब्दस्य कः अर्थः? कोऽपि अर्थो नास्ति। चित्रगुस्वामी इत्यर्थः स्वीकर्तव्यः इत्यत्र तात्पर्यग्राहकः। चित्रगुस्वामी इत्यर्थो नास्ति खलु। सामान्यतः लोके चित्रशब्दस्य चित्रवर्णः इत्येव अर्थः। प्रकृते चित्रशब्दस्य कः अर्थः? चित्रगुस्वामी इति। कुतः? पदेनैव अर्थः बोधनीयः, वाक्यादर्थो न बोधनीयः इति निर्बन्धः। यत्र क्लेशः आयाति तन्मते ते किं कुर्वन्ति? पदे एव लक्षणां स्वीकृत्य व्यवस्थापयित्वा इतरम् अवशिष्टं यत् पदं तत् तात्पर्यग्राहकम् इति व्यवस्थापयन्ति। तदस्माकं मते नास्ति। एवं चेत् किं जातम्? इदानीं एवं चेत् नैयायिकः इदानीं पृच्छति, इदं सर्वम् अवगतं खलु। अतः वाक्ये शक्तिर्नास्ति, वाक्यं कमपि अर्थं न बोधयति।
नैयायिकानां मते तु चित्रगुः इत्यस्मिन् शब्दे तु शक्तिः गम्यन्ते एव। तदेव खलु चित्रगुः इत्यत्र कस्मिन् पदे तदेव चित्रगुः इति न तत्रैव चित्रशब्दस्य कः अर्थः चित्रगुस्वामी इत्यर्थः गोपदस्य कोऽपि अर्थो नास्ति केवलम् अस्य अर्थस्य तात् अत्र चित्रशब्दस्य चित्रगुः चित्रगोस्वामिपरता इति अर्थं वक्तुमेव गोशब्दः प्रयुज्यते गोशब्दस्य कोऽपि अर्थो नास्ति नाम चित्रगुस्वामी चित्रगोसम्बन्धि स्वामी इति वक्तुं वाक्यमपेक्षते वा पदमपेक्षते वा तन्मते पदमेव अपेक्षते पदस्यैव कार्यं तत् वाक्यस्य कुत्रापि कार्यमेव नास्ति भोः पदे लक्षणा क्रियते। पूर्वपदे लक्षणा क्रियते तत् विशिष्टं पदं नास्ति अस्माकं विशिष्टं पदमस्ति अतः सः वदति तद्रीत्या आलोचनीयम् अवगतं वा पूर्वपदं नाम किं तन्मते पदं नाम सुबन्धमेव नास्ति खलु शक्तं पदं खलु तादृशपदसमुदायः सुतरां प्रसिद्ध्यति एकतिङ्गर्थार्थबोधकत्वं क्रियया सम्बन्धः अपेक्षते इत्यादि निर्बन्धाः तस्य न सन्ति कदाचित् तादृशं पदत्वं स्वीकृत्य अस्माभिरपि व्यवहारः क्रियते इति अन्या कथा परन्तु यदा सूत्राणां योजना तदा तादृश्याः पदसंज्ञायाः उपयोगो नास्ति इति विशेषः नाम शक्तं पदमिति